वीर्याणि मानुषा गणो गुष्यन्तर्विश्वानि विमलराजिनाति अच्छा गिरामतुजो देवयन्तिर्यन्ति द्रवणं भिक्षमाणाः तदन्द्रशगं सप्रदे गद्यस्वञ्चगं हव्यवाहमरदिं मानुषाणाम् अग्ने त्वमस्मद्यजोऽध्यमेवानग्निद्राभ्यमन्तकृष्टेः पुनरुत्पद्भ्यं विनायते वक्षां विश्वेभिरजरेभिर्विजत्रा अग्ने नुजस्महरये अग्ने त्वं पारयनव्यो अस्मान् स्वस्तिभिरज दुर्गाणि विश्वा पोश्च पृथिवी बहुलान उर्वे भवातोकाय तमजाय संयोः प्रकारवो मननावत्स्यमाना देवद्रेजेन्न यथा देवयन्तः दक्षिणावाड्वाजिने प्राच्येति हविर्फलं जग्नजे घृदाजिः सकृत्तेऽग्ने नमः त्रिस्ते नमः त्रिस्ते नमः चतुस्ते नमः पञ्चकृत्वस्ते नमः दशकृत्वस्ते नमः शतकृत्वस्ते नमः सहस्रकृत्वस्ते नमः अपरिमितकृत्वस्ते नमः नमस्ते अस्तु मामाहिगुंसे नमस्ते गारः पत्याय नमस्ते दक्षिणा